नमः सर्वेभ्यो। अहं डॉक्टर छायाकांत साहू। अधुना प्रथमे अहं मम परिचयं किञ्चित् उपस्थापयामि। अहम् उत्कलप्रदेशात् आगच्छामि। तत्र मम प्रारम्भिकी शिक्षा उत्कलप्रदेशे गुरुकुले एव अभवत्, उत्तरमध्यमपर्यन्तं। तदनु तिरुपतिस्थ राष्ट्रीयसंस्कृतविश्वविद्यालये मया शास्त्रीकक्षां समाप्य तदनु नवदेहलीस्थ जवाहरलाल नेहरू विश्वविद्यालये आचार्योपाधिम् अधिगतम्। ततः पुनः अहं श्री लाल बहादुर शास्त्री राष्ट्रीयसंस्कृतविश्वविद्यालयात् विद्यावारिधि उपाधिम् अधिगतवान् अस्मि। अधुना अत्र वयम् अस्मिन् अवसरे भारतीयज्ञानपरम्परा इति विषयम् अधिकृत्य तत्रापि उत्कलेषु आधुनिकसंस्कृतसाहित्यपरम्परा या विद्यते तद्विषये किञ्चित् पठिष्यामः या आलोचनां करिष्यामः। तत्र भारतीयज्ञानपरम्परा या अस्ति सा वैदिककालादेव निरन्तरम् अद्यपर्यन्तं प्रचलति। भारतीयज्ञानपरम्परा इति यदा वयं पश्यामः तद् एकवचने प्रयुक्ता विद्यते। परम् अयं यः शब्दः वर्तते, भारतीयज्ञानपरम्परा इति शब्दः वर्तते, तत् एकवचने प्रयुक्ता विद्यते। परम् अस्माकं व्याकरणशास्त्रे कश्चन सिद्धान्तः वर्तते, जातौ एकवचनम् इति। अनया दृष्ट्या यदि उदाहरणरूपेण पश्यामः, मनुष्यः सामाजिकप्राणी विद्यते। अस्मिन् यदि मनुष्यः केवलं कश्चन एकः मनुष्यः न स्वीक्रियते, अपि तु तत्र पृथिव्यां येऽपि मानवाः समग्रः मानवजातिः स्वीक्रियते। एवम् अस्मिन्नपि ज्ञानपरम्परायां काचन एका परम्परा न स्वीक्रियते, अपि तु भारतीये प्रचलमानाः सर्वाः अपि परम्पराः भारतीयज्ञानपरम्परायाम् आगच्छन्ति। तत्र अस्यां परम्परायां यथा वेदपरम्परा विद्यते, दर्शनपरम्परा विद्यते, योगपरम्परा विद्यते, कलापरम्परा विद्यते, मन्दिराणां इत्यादीनां निर्माणकला प्रवर्तते, साहित्यपरम्परा विद्यते, व्याकरणपरम्परा विद्यते। एवं सर्वेपि परम्पराः अस्यां भारतज्ञानपरम्परायां समाहिताः विद्यन्ते। मध्ये अस्य ज्ञानपरम्परायाः चर्चा प्रायतः न दृश्यते स्म, परम् अधुना भारतीयसर्वकारेण या नूतना राष्ट्रीयशिक्षानीतिः समारब्धा, तस्मिन् अस्य भारतीयज्ञानपरम्परायाः कश्चन प्रभागः तत्र समाविष्टः वर्तते, येन अधुना तस्य समाजे आधुनिकपरिप्रेक्ष्ये तस्य काश्चन महत्ता विद्यते। अधुना या साम्प्रतिकसमाजे या ज्ञानपरम्परा प्रचलति, तत् केवलम् अर्थोपार्जनाय एव। शिक्षाप्रणाली या प्रचलति तत् केवलम् अर्थोपार्जनाय एव चलति। तस्य केवलम् एकः एव उद्देश्यः अस्ति, अर्थोपार्जनमेव तस्य केवलम् उद्देश्यः। परन्तु अस्माकं या प्राचीना ज्ञानपरम्परा आसीत्, तत्र केवलम् अर्थोपार्जनमेव नासीत्, अपि तु सर्वेषामपि चतुर्वर्गाणां प्राप्तिः एव तस्य मुख्य उद्देश्यम् आसीत्। सर्वादौ तत्र धर्मस्य कथं तत्र बालकः धर्मम् आचरेयुः, धर्मस्य शिक्षा प्रदीयते स्म, येन तस्य चरित्रशिक्षा अपि प्रदीयते स्म, येन सः अग्रे गत्वा धर्माचरणं कुर्वन् अर्थोपार्जनं करिष्यति। पुनः अर्थोपार्जनेन तत्र अन्येपि चतुर्वर्गेषु ये सन्ति काममोक्षादिकं तेषामपि प्राप्तिः भवेदिति तस्य प्राचीनशिक्षाप्रणाल्याः उद्देश्यः आसीत्। अस्याः भारतीयज्ञानपरम्परायाः बहुविधासु परम्परासु साहित्यपरम्परापि अभिन्ना वर्तते। तत्र अधुना वयम् उत्कलेषु आधुनिकया संस्कृतपरम्परा विद्यते तमधिकृत्य किञ्चित् चर्चयामः। ऋषिमनीषिभिः क्रान्तदर्शी कविभिश्च प्रवाहितेयं संस्कृतमन्दाकिनी वैदिककालात् आरभ्य अद्यापि निरवच्छिन्नतया सा साहित्यपरम्परा प्रवहति। प्रत्येकस्मिन् युगे अस्यां सततं प्रवहन्ति हृदयसंवेद्याः सरसाः काव्यधाराः। भास, कालिदास, श्रीहर्ष, भवभूति, बाणभट्ट, दण्डी प्रभृति महाकविभिः सम्यक् परिपुष्टा एषा संस्कृतसाहित्यधारा अद्यापि अवच्छिन्नरूपेण तद्वत् प्रवहति यथा सहस्रवर्षेभ्यः पूर्वम्। अद्यापि अनेके साहित्यकाराः स्वविविधरचनाभिः सर्जनात्मकं साहित्योद्यानं निरन्तरं पल्लवितं पुष्पितं च विदधति। एवमेव समकालिके
समकालिकेऽपि संस्कृतसाहित्ये रचनासङ्ग्रहाणां नानाविधपत्रपत्रिकाणां च माध्यमेन प्रायः सर्वासु प्राचीन अर्वाचीनविधासु सर्जनात्मकं साहित्यकर्म निरन्तरं दृश्यते। पुराकालादेव इयं भारतभूमिः महत्याः संस्कृतेः सभ्यतायाः च जन्मदात्री अस्ति। अस्याः समृद्ध सांस्कृतिकपरम्परायाः संरक्षणे संवर्धने च अस्य उत्कलप्रदेशस्य अतुलनीयं योगदानं वर्तते। न केवलं काव्यनाटकादिरचनासु अपि तु संस्कृतसाहित्यस्य सर्वेषु क्षेत्रेषु यथा तत्र आदौ वेदेषु यः अथर्वणः पिप्पलादशाखा वर्तते, पुराणेषु स्कन्दपुराणस्य उत्कलखण्डः भवतु, श्रीमद्भगवतस्य श्रीधरस्वामिकृता श्रीधरी टीका वा भवतु, काव्ये जयदेवस्य गीतगोविन्दं भवतु, काव्यशास्त्रे विश्वनाथकविराजस्य साहित्यदर्पणः, नाटके मुरारेः अनर्घराभवं, विद्याधरस्य एकावली, कथासाहित्ये पुनः विष्णुशर्मणः पंचतंत्रं, बौद्धसाहित्ये इंद्रभूतेः ज्ञानसिद्धिः, स्मृतिसाहित्ये शम्भुकरस्य स्मृतिसमुच्चयादयः प्रमुखाः संस्कृतकृतयः अद्यापि अविस्मरणीयाः सन्ति। एते तु प्रसिद्धाः कृतयः सन्ति। अस्माकम् उत्कलप्रदेशे या साहित्यपरम्परा विद्यते तस्य आद्यस्वरूपं यदि पश्यामश्चेत् तस्य ईशापूर्व तृतीयशताब्दीतः उत्कलप्रदेशस्य इतिहासः स्पष्टतया ज्ञायते। तस्मादेव कालात् अस्मिन् प्रदेशे संस्कृतसाहित्यस्य दीर्घा समृद्धा च परम्परा अनवरतं प्रवहन्ती दृश्यते। तात्कालिक साहित्यिक सांस्कृतिक रचनाः अद्यापि शिलालेखेषु, अभिलेखेषु, स्तम्भलेखेषु, ताम्रलेखेषु च सुरक्षितरूपेण विद्यमानाः सन्ति। एते अभिलेखाः न केवलं राजनैतिक सामाजिक स्थितीनां साक्ष्यं वहन्ति अपि तु उत्कलप्रदेशस्य संस्कृतभाषायाः प्राचीनप्रयोगपरम्परामपि दर्शयन्ति। तदनन्तरं साहित्यरचनाग्रन्थपरम्परायाः यः इतिहासः एतत्तु अभिलेखम् आसीत्, परं या रचना ग्रन्थरूपेण या रचनापरम्परा यः दृश्यते सुव्यवस्थितरूपेण प्रवर्तते तत्र विष्णुशर्मणा विरचितं पंचतन्त्रं प्रथमं प्रमुखं च काव्यत्वेन परिगण्यते। अत्र केषाञ्चन प्रश्नाः अपि भवेयुः यत् विष्णुशर्मा तु कश्मीरप्रदेशे आसीत्, दाक्षिणात्यः वा आसीत्, परं तत्र डॉक्टर शरच्चन्द्रबेहेरा महोदयः तस्य इतिहासकारः वर्तते, तस्य कश्चन प्रबन्धः वर्तते, तत्र तेन विष्णुशर्माणम् उत्कलीयः इति निर्दिष्टः वर्तते। सप्रमाणं तत्र अनेकैः शिलालेखादिभिः प्रमाणं स्वीकृत्य तेन विष्णुशर्माणम् उत्कलीयः इति स्वीकृतं वर्तते। तस्मादेव कालात् अस्मिन् प्रदेशे संस्कृतकाव्यरचनायाः धारा प्रचलति। सा परंपरा केवलम् अस्मिन् प्रदेशे एव सीमिता नाभवत्, अपि तु अत्रत्याः संस्कृतिं, साहित्यं, कलां च सम्पूर्णे भारते ससम्मानं प्रतिष्ठिता। साहित्यदृष्ट्या प्राचीनकाले सम्पूर्णे भारते पुरीप्रदेशः विद्यानगरीति प्रसिद्धः आसीत्। अत्रागत्य चैतन्यमहाप्रभुः, रामानुजाचार्यः आदयः अनेकाः महापुरुषाः स्वकीर्तिम् इतिहासस्य स्वर्णिमे पृष्ठे अंकितवन्तः। ततः परं बहवः नाटककाराः अत्रागत्य स्वनाट्यकौशलं प्रादर्शयन्। द्वादशशताब्द्यां महाकवि जयदेवः गीतगोविन्दम् इति अनुपमं गीतिकाव्यं विरच्य संस्कृतवाङ्मये अद्यापि पूजास्थानम् अलङ्करोति। तस्मात् कालादेव संस्कृतसाहित्ये भक्तिपरम्परायाः काचन अभिनवपरम्परा प्रारब्धा। ततः पुनः जयदेवात् अनन्तरं काव्यशास्त्रक्षेत्रे विश्वनाथकविराजस्य आगमनम् अभवत्। विश्वनाथकविराजेन साहित्यदर्पणम् इति सुप्रसिद्धस्य ग्रन्थस्य निर्माणम् अकरोत्। यः ग्रन्थः अद्यापि काव्यशास्त्रक्षेत्रे प्रमुखं स्थानं भजते। अद्यापि तस्य ग्रन्थं साहित्यदर्पणः इति ग्रन्थः अद्यापि विविधेषु विश्वविद्यालयेषु पाठ्यक्रमरूपेण पाठ्यते। पुनश्च तदनु नाट्यसाहित्यक्षेत्रे रायरामानन्देन जगन्नाथवल्लभम् इति गीतिनाट्यं विरचितं, यच्च संस्कृतसाहित्यस्य कृते महते गौरवाय समजायत। अनेन इदं नाटकं गीतिनाट्यम् आसीत्। इयं च गीतिनाट्यरूपेण कश्चन नवीना परम्परा प्रारब्धा अभवत् संस्कृतसाहित्ये अस्मादेव।
तदनु अनेके तदवर्तिनः अनेके नाटककाराः इमां विधाम् अवलम्ब्य गीतिनाट्यं रचितवन्तः। तद् उत्कलीयसाहित्ये भवतु वा संस्कृतसाहित्ये एवम् अनेकानां नाटकानां रचना प्रारब्धा। तदनु 16-17 शताब्दी समये उत्कलेषु चम्पूकाव्यविधायां कवयः प्रवृत्ताः अभवन्। तस्मात् एव कालात् कवयः गद्यसाहित्यं पद्यसाहित्यं च समाहितरूपेण ते चम्पूकाव्यं विरचितवन्तः। यथा बलदेवसूर्यरथस्य चम्पूकाव्यानि, चन्दनचम्पू, चन्दनयात्राचम्पू, भगवन्तं जगन्नाथम् उद्दिश्य तत्र सर्वाणि बहूनि काव्यानि तत्र विरच्यन्ते। एवं प्रकारेण प्राचीनसंस्कृतसाहित्ये उत्कलप्रदेशस्य योगदानम् अविस्मरणीयम् आसीत्। एतत्तु अभवत् प्राचीन 19विंशतिशतकपर्यन्तं या साहित्यपरम्परा उत्कले आसीत् तस्य विषये किञ्चित् चर्चा वयं आलोचितवन्तः। अधुना अस्याः गौरवशाली या परम्परा आसीत्, साम्प्रतिकसमाजेपि एषा परम्परा अनवरतं प्रचलति, ततोधिकं प्रचलति। पुरा याः विरचनाः जायन्ते तस्मात् अधुनापि ततोधिकं रचनाः कविभिः विरच्यन्ते। साम्प्रतिकसमाजस्य प्रासङ्गिकताम् उपयोगितां चाधृत्य आधुनिकोत्कलीयसंस्कृतकवयः तत्सदृशमेव साहित्यम् अधुनापि सर्जयन्ति। आधुनिकवैज्ञानिकयुगे संस्कृतसाहित्यस्य स्वरूपे साक्षात् परिवर्तनं समनुभूयते। अधुना येऽपि सामाजिकविषयप्रसङ्गाः वर्तन्ते, यथा नारीजागरणं, देशात्मबोधकता, दुर्नीतिः, राजनैतिकस्थितिः, भ्रष्टाचारः, कुरीतयः, भौतिकसभ्यतायाः नूतनमार्गाः, पाश्चात्यसभ्यतायाः प्रवाहः, पुनः तज्जन्यविपर्ययश्चेत्यादयः विविधाः विषयाः अङ्गीकृत्य संस्कृतसाहित्ये कवयः स्वकाव्यं रचयन्ति। तत्र अधुना काव्यं तु रचयन्ति, परम् अधुना सर्वत्र पद्यसाहित्ये कथम् उत्कलीयकवीनां योगदानं वर्तते, गद्यसाहित्ये कथम् उत्कलीयकवीनां योगदानं वर्तते, पुनः चम्पूसाहित्ये कथम् उत्कलीयकवीनां योगदानं वर्तते, तत्रापि विशिष्टरूपेण अनुवादसाहित्यमपि कश्चन अभिनवप्रयासः आधुनिकैः क्रियते, यश्च महत्त्वपूर्णः विद्यते। तदपि अत्र वयम् आधुनिकप्रसङ्गे किञ्चित् आलोचयिष्यामः। तत्रादौ पश्यामः पद्यविधायां संस्कृतसाहित्यं प्रति उत्कलीयानां कथं योगदानं वर्तते। प्रायः श्रीहर्षस्य समयादेव उत्कलेषु संस्कृतमहाकाव्यानां रचनापरम्परा दृश्यते। तस्यां परम्परायां प्रणीतेषु महाकाव्येषु 11 शताब्दौ कृष्णानन्दसान्ध्विग्रहिकमहापात्रस्य सहृदयानन्दमहाकाव्यं, विश्वनाथकविराजस्य राघवविलासं, हरेकृष्णपुरोहितस्य राधाविलासं, यतीन्द्ररघुत्तमतीर्थस्य मुकुन्दविलासं, रायदिवाकरमिश्रस्य भारतामृतमहाकाव्यं, गङ्गाधरमिश्रस्य कोसलानन्दमहाकाव्यं, हरधरमिश्रस्य वसन्तोत्सवमहाकाव्यं चेत्यादीनि महाकाव्यानि सुप्रसिद्धानि सन्ति। तद्वत् अद्यापि आधुनिककाले 19 बहुभिः आचार्यैः आधुनिकसमयमस्ति, जगन्नाथात् परमेव आधुनिकसमयं स्वीकुर्वन्ति। तर्हि आधुनिकसमये उत्कलीयाः कवयः यथा गणेश्वररथमहोदयः श्रीपुरुषोत्तमचरितं महाकाव्यं विरचितं, यतिराज आचार्यः माधवविलासकाव्यं विरचितम्, अनन्तत्रिपाठिशर्माणः, येषां महद् योगदानं वर्तते आधुनिकसंस्कृतसाहित्ये। तेपि लावण्यवती इति महाकाव्यं विरचितं, पुण्डरीकाक्षमिश्रमहोदयः सुदामाचरितमिति महाकाव्यं विरचितं। तत्र संस्कृतवाङ्मयेषु प्रसिद्धाः आचार्याः दिगम्बरमहापात्रमहाभागाः सुरेन्द्रचरितमिति महाकाव्यं विरचितवन्तः। पुनः आधुनिकसंस्कृतसाहित्ये समग्रे भारते सुप्रसिद्धाः कवीत्युपाधिना विभूषिताः हरिकृष्णशतपथीवर्याः भारतायनं, विश्वायनं च महाकाव्यं विरचितवन्तः। एवं प्रकारेण एतानि महाकाव्यानि प्रामुख्यं भजन्ति। तदनु उत्कलसाहित्ये एतत्तु महाकाव्यम् अभवत्। अधुना खण्डकाव्यं पश्यामः। खण्डकाव्यमपि तत्र बहुधा खण्डकाव्यस्य विभाजनं वर्तते। गीतिकाव्यं, शतककाव्यं, स्तोत्रकाव्यं, लहरीकाव्यम् एते विभागाः सन्ति खण्डकाव्यस्य। एतेषु सर्वेषु विभागेषु उत्कलेषु साहित्यस्य सृष्टिरभवत्। आधुनिककालेपि साहित्यस्य अगणिताः रचनाः कविभिः विरच्यन्ते खण्डकाव्यम् अधिकृत्य। यथा तत्र कश्चन उदाहरणमात्रम् अत्र अहं प्रयच्छामि, येन किञ्चित्
दिग्दर्शनमेव भवतु। तत्र यथा नारायणदासस्य त्रिरङ्गपताकातले प्रमोदचन्द्रमिश्रस्य उत्कलगौरवं, सूर्यमणिरथस्य कश्मीरोदयम्, एतत् उत्कलगौरवं कश्मीरोदयं च यात्रासाहित्यरूपेण अपि स्वीकर्तुं शक्यते। पुनश्च नारायणदासस्य या त्रिरङ्गपताकातले इति काव्यं वर्तते तत् देशभक्तिपरकं काव्यं वर्तते। पुनश्च तत्र न केवलं देशभक्तिपरकं यात्रादिपरकं, पुनस्तत्र ब्रजसुन्दरमिश्रमहोदयस्य रहस्यरासम् इति कश्चन शृङ्गारपरकं खण्डकाव्यं वर्तते। पुनः तत्र शतककाव्येषु अपि भगवन्तं जगन्नाथम् उद्दिश्य अनेकानि शतककाव्यानि विरचितानि वर्तन्ते। पुनस्तत्र दूतकाव्येषु अपि रामनाथमिश्रस्य मित्रोक्तिः, प्रमोदचन्द्रमिश्रस्य बहुसंख्यकानि दूतकाव्यानि सन्ति, यथा प्रज्ञादूतं, मलयदूतं, स्मृतिदूतं, स्वप्नदूतं चेत्यादीनि सुप्रसिद्धानि सन्ति दूतकाव्येषु। तत्र स्तोत्रकाव्येषु अपि वैकुण्ठविहारिनन्दस्य शरणागतिस्तोत्रं, गोविन्दचन्द्रमिश्रस्य वदनपञ्चाशिकास्तोत्रं, मुरलीध्वनिसप्ततिश्च, भागवतदास शर्मणः महालक्ष्मीस्तोत्रम् इत्यादीनि प्रसिद्धानि सन्ति, इत्यादीनि काव्यानि प्रसिद्धानि सन्ति। तत्र पुनः लहरीकाव्येषु नारायणदासस्य कारगिल्लहरी, रवीन्द्रकुमारवर्यस्य अनुकूललहरी, सुरेन्द्रमोहनमिश्रमहोदयस्य सौभाग्यलहरी चेत्यादीनि लोकगोचराणि सन्ति। पुनस्तत्र लघुकाव्यं रचनासु सर्वाधिकेन तत्र खण्डकाव्यानां रचना, मुक्तककाव्यानां प्राचुर्यं तत्र दृश्यते। मुक्तककाव्यम् इत्युक्ते तत्र बहूनां काव्यानां तत्र समाहारः एकस्मिन् ग्रन्थे विद्यते। तत् मुक्तकग्रन्थमिति स्वीक्रियते आधुनिकैः कविभिः। तत्र सङ्कलनं भवति, कवितानां सङ्कलनं भवति, कवितानां सङ्कलनं भवति, शतकग्रन्थानां कम्पनोति, एवं एते सङ्कलिताः ग्रन्थाः मुक्तकग्रन्थारूपेण स्वीक्रियन्ते। तत्रापि उत्कलीयसारस्वतसाधकेषु प्रफुल्लकुमारमिश्रेण नैकानि नव्यकाव्यानि विरचितानि सन्ति। यथा तस्य चित्रकुरङ्गी वर्तते, तव निलये वर्तते, ब्रह्मनाभिः वर्तते, कोणार्के विद्यते, चित्राङ्गदा इत्यादीनि प्रसिद्धानि सन्ति। पुनस्तत्र आचार्य वनमाली विश्वालमहाभागाः अपि आधुनिकाः साहित्यकाराः सुप्रसिद्धाः विद्यन्ते। तेषामपि कवितासङ्ग्रहस्य सुदीर्घा पङ्क्तिः विद्यते, यथा सङ्गमेनाभिरमा, व्यथा, ऋतुपर्णा, प्रियतमा, वेलेण्टैन् डे सन्देशः चेत्यादयः। पुनस्तत्र आधुनिकशिरोमणयः श्रीनिवासरथमहोदयानां तदेव गगनं शैवधारा इत्याख्यम् आधुनिकं काव्यं कविताकामिनी रसिकानां चेतांसि अधुनापि रञ्जयति। एतत्तु अभवं पद्यसाहित्यं। पुनस्तत्र गद्यविधायामपि आधुनिको उत्कलीयकवीनां कथं योगदानं वर्तते तत् पश्यामः। आधुनिकसंस्कृतगद्यसाहित्यं भाषाशैल्या दृष्ट्या अनेकधारासु विभक्तम् अस्ति। केचन लेखकाः बाणभट्टस्य पाञ्चाली शैलीमाश्रित्य अद्यापि गद्यं प्रणीयन्ते। पुनश्च तत्र दण्डिनः सरलां सुरुचिपूर्णां शैलीम् अनुसरन्ति केचित् कवयः। कतिपये तु सम्पूर्णतया अलङ्काररहितं काव्यमपि, ललितपदबन्धं काव्यमपि विरचयन्ति। सामान्यतया एषा या शैली वर्तते, आधुनिक सरला शैली या वर्तते, माधुर्यपूर्णा या शैली वर्तते, आधुनिकसंस्कृतनिबन्धेषु, लघुकथासु, कथाप्रबन्धेषु च दृश्यते। आधुनिककाव्यशास्त्रकारेण अभिराजराजेन्द्रमिश्रमहोदयेन तस्य कस्मिंश्चित् ग्रन्थे आधुनिकगद्यसंसृष्टेः 4 रूपाणि तेन स्वीकृतानि सन्ति। तद्यथा लघुकथा, दीर्घकथा, कथानिका, उपन्यासश्च। साम्प्रतिके उत्कले विरचितासु लघुकथासङ्ग्रहेषु केशवचन्द्रदासस्य उर्मिचूडा, केशवचन्द्रदासमहाभागाः आधुनिकगद्यसाहित्यस्य प्रवर्तकाः इति कथने नातिशयोक्तिः संलक्ष्यते। तैः बहुविधानि बहुकाव्यानि, उपन्यासकाव्यानि, कथाकाव्यानि, लघुकाव्यानि विरचितानि सन्ति। तस्य महोदयस्य उर्मिचूडा, दिशा विदिशा, निम्नपृथिवी, पताका इत्यादयः लघुकथाः प्रसिद्धाः सन्ति। पुनस्तत्र रवीन्द्रकुमारपण्डा-महोदयः छिन्नछाया इति कथाग्रन्थं विलिखितवान्। तदनु प्रमोदकुमारनायकस्य कथासप्ततिः, उवाचकण्डुकल्याणं च, नारायणदासस्य गङ्गे यमुने चैव, पुनः भागीरथीनन्दमहोदयस्य तस्मिन् दिने इत्यादयः कथासाहित्ये प्रसिद्धाः सन्ति। संस्कृतसाहित्यस्य गद्यविभागे उपन्यासस्य स्वतन्त्रमेकं महत्त्वपूर्णं स्थानं विद्यते। अर्वाचीन उत्कलीय संस्कृत वाङ्मये विरचितेषु उपन्यासेषु केशवचन्द्रदासस्य उपन्यासग्रन्थाः
लोकप्रसिद्धाः सन्ति। न केवलम् उत्कले समग्रेपि भारतवर्षे तस्य उपन्यासग्रन्थाः सहृदयपाठकैः समाद्रियते। तद् यथा तेषाम् उदाहरणं यथा रीतं, विसर्गः, तिलोत्तमा, प्रतिपदम्, अरुणा, निकषा, अञ्जलि, आवर्तं, मधुयानं, शशिरेखा, ओम शान्ति इत्यादयः प्रसिद्धाः सन्ति। एवं तेषां मन्ये सम्भवतः 12 रचनाः ग्रन्थाः सन्ति, उपन्यासग्रन्थाः विलसन्ति। यात्रावृत्तान्तेषु अपि यात्राकाव्यमपि तत्र अभिनवा विधा वर्तते। तत्र दिगम्बरमहापात्राणां पाश्चात्यसंस्कृतं, पुनः गोपबन्धुमिश्रवर्याणां रशियाशतकं, गोपबन्धुमिश्रमहाभागानामपि यात्रासाहित्यं, पुरस्तात् पैरिस् इति यात्रासाहित्यं वर्तते। तदनु एतद् अभवत् पद्यसाहित्यं गद्यसाहित्यम्। अधुना गद्यपद्ययोः सम्मेलनेन या चम्पूसाहित्यं प्रवर्तते तत्र पश्यामः। संस्कृतसाहित्ये गद्यकाव्यम् अतिरिच्य उभयः सम्मिश्रणरूपेण चम्पूकाव्यविधायाः संरचनापि जायते। यद्यपि स्वरूपतः नीतिकथामिव चम्पूकाव्यं गद्यपद्ययोः समन्वयं भवति, तथापि एतयोः महदन्तरं तत्र विद्यते। चम्पूकाव्येषु एकतः गद्यकाव्यस्य सौन्दर्यं परिलक्ष्यते, अपरतश्च महाकाव्येषु प्राप्यमाणाः छन्दोबद्धाः रागलयात्मकाः अलङ्कृतपद्यरचनाः अपि तत्र शोभां वर्धयन्ति। उपलब्धासु चम्पूरचनासु महाकवि त्रिविक्रमभट्टस्य नलचम्पू प्रथमाकृतिः विद्यते। एवं उत्कलीयसंस्कृतसाहित्ये लिखितानां केषाञ्चन प्रमुखचम्पूकाव्यानां विवरणम् अहमत्र नामानि अत्र प्रयच्छामि, येन केवलं तत्र नामानि एव अत्र पश्यामः। यदि अस्य विषये चर्चां करिष्यामः चेत् महान् चर्चा तत्र भविष्यति। उत्कलीयसंस्कृतसाहित्ये लिखितानां केषाञ्चन प्रमुखानां चम्पूकाव्यानां नामानि यथा नीलकण्ठवाचस्पतिनः गङ्गाधरचम्पू, पण्डितगोविन्दचन्द्रमिश्रस्य प्रसेनविजयचम्पू, रम्भापराधेयचम्पूः, सुदर्शनमिश्रस्य सुदर्शनचम्पूः, भागीरथीनन्दशर्मणः ब्रजेन्द्रविलासचम्पू इत्यादीनि चम्पूकाव्यानि प्रसिद्धानि सन्ति। रूपकक्षेत्रेषु अपि प्राचीनकालादेव पुरीप्रदेशस्तु प्रसिद्धः एव आसीत् नाटकाभिनयार्थं। तत्र अनेके बहवः कवयः विभिन्नेषु प्रदेशेषु अत्र समागत्य नाटकानाम् अत्र पुरीप्रदेशे नाटकानाम् अभिनयं कुर्वन्ति स्म। तत्र आधुनिकेषु रचनाकारेषु कंसनिषूदनं कस्य यतिराजाचार्यस्य स्यमन्तकाभ्युदयं नाटकं, कलाकरविलासः, रामचन्द्रमिश्रस्य नाटकानि यथा बाजीराउतः, प्रायश्चित्तः, श्रीरामविजयः, बनमाली विश्वालस्य धर्मपदस्य पितृभक्तिः, उन्मत्तः, शिशुनाटकम् अथवा बालनाटकेषु पण्डा रवीन्द्रकुमारमहोदयस्य यो मे भक्तः समे प्रियः चेत्याः कृतयः आधुनिकदृष्ट्या समुपादेयताम् आवहन्ति। एवं सर्वासु विधासु उत्कलेषु आधुनिकसंस्कृतसाहित्ये रचनाः सञ्जायन्ते। अनुवादविधायामपि तत्र उत्कलीयकवीनां महद्योगदानं विद्यते। आधुनिकसंस्कृतसाहित्ये गद्यपद्यम् अतिरिच्य अनुवादसाहित्यमपि वर्तते। तत्र अनुवादसाहित्यपरम्परायां पण्डित अनन्तत्रिपाठीशर्माणः उपेन्द्रभञ्जप्रणीतस्य लावण्यवती इत्याख्यस्य महाकाव्यस्य संस्कृते अनुवादं कृतवन्तः। तैः आचार्यैः तत्र आङ्ग्लभाषाणां नाटकानामपि संस्कृते तैः अनुवादं कृतवन्तः सन्ति। पुनस्तत्र पण्डितनारायणार्थस्य अपूर्णगाथा, ओडियाभाषायां विरचितस्य रुद्रासुधानिधि प्रबन्धस्य संस्कृतानुवादः विद्यते। गुरुणां भागीरथीनन्दामहोदयानामपि ओडियाभाषातः याज्यसेनी इति उपन्यासस्य संस्कृतानुवादः सुप्रसिद्धः वर्तते। एवं तत्र अनुवादसाहित्येपि उत्कलीयानां प्रभूतं योगदानं वर्तते। एवं अनेन स्पष्टं प्रतीयते यत् ज्ञायते यत् उत्कलीयकवीनाम् आधुनिकेषु प्राचीनासु सर्वासु विधासु, आधुनिकासु अभिनवासु विधासु च सर्वासु विधासु उत्कलीयकवीनां महद् योगदानं वर्तते। अनेन उत्कलस्य या रचनासम्भारः वर्तते तत् प्राचुर्यपूर्णं विशालं च वर्तते। अन्ते एतत् वक्तुमिच्छामि, तत्र हरे कृष्ण मेहेर महाभागानां कश्चन श्लोकः अन्ते विद्यते। तस्य अन्ते अहम् उपस्थापयितुम् इच्छामि। तत् अस्ति प्राचीनत्वं समाश्रित्य नवीनत्वं वितन्वती वहन्ती सन्ततं धारा भारते एषा भारत भारती।
इति सम्